श्रीनागकवचं नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः। श्रीसर्पस्तोत्रम् ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रुद्रलोके च ये सर्पास्तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा मलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा समुद्रे चैव ये सर्पाः पाताले चैव संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वताग्रेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा
रसातले च ये सर्पाः अनन्ताद्याः महाविशाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रुद्रलोके च ये सर्पास्तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा मलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा समुद्रे चैव ये सर्पाः पाताले चैव संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वताग्रेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा पृथिव्यां चैव ये सर्पाः विलसंस्थिताः
नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्याः महाविशाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। नागराजस्य देवस्य कवचं सर्वकामदम् ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकम् वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकीप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पास्तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। मलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। समुद्रे चैव ये सर्पाः पाताले चैव संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वताग्रेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा।
पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पाः अनन्ताद्याः महाविशाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकं मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा विष्णुलोके च ये सर्पाः वासुकीप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रुद्रलोके च ये सर्पास्तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा मलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा समुद्रे चैव ये सर्पाः पाताले चैव संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ये सर्पाः पर्वताग्रेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति
नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्याः महाविशाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः। ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः। देवता नागराजस्तु फडामणिविराजितः। सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा। कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकं। वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः। उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम्। मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु। वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः। तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः। महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः। उत्तरे कम्बलः पातु ईशान्यां नागभैरवः। ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः। सदा सर्वत्र मां पातु नागलोकाधिनायकाः। ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकीप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पास्तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। मलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। समुद्रे चैव ये सर्पाः पाताले चैव संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वताग्रेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा।
ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्याः महाविशाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। नागराजस्य देवस्य कवचं सर्वकामदम् ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकम् वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पास्तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। मलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। समुद्रे चैव ये सर्पाः पाताले चैव संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वताग्रेषु दरीसन्धिषु संस्थिताः
नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्याः महाविशाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः। ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः। देवता नागराजस्तु फडामणिविराजितः। सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा। कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकम्। वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः। उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम्। मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु। वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः। तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः। महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः। उत्तरे कम्बलः पातु ईशान्यां नागभैरवः। ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः। सदा सर्वत्र मां पातु नागलोकाधिनायकाः। ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकीप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पास्तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। मलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। समुद्रे चैव ये सर्पाः पाताले चैव संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा।
ये सर्पाः पर्वताग्रेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्याः महाविशाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्द ईरितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फडामणिविराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कर्कोटको नेत्रयुग्मं कपिलः कर्णयुग्मकम् वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमः उदरं धृतराष्ट्रश्च वज्रनागस्तु पृष्ठकम् मर्माङ्गमश्वसेनस्तु पादावश्वतरोवतु वासुकिः पातु मां प्राच्ये आग्नेयां तु धनञ्जयः तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः उत्तरे कम्बलः पातु ईशान्यां नागभैरवः ऊर्ध्वं चैरावतोधस्तात् नागभेतालनायकः सदा सर्वत्र मां पातु नागलोकाधिनायकाः। ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकीप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पास्तक्षकप्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेन च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। मलये चैव ये सर्पाः कर्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। समुद्रे चैव ये सर्पाः पाताले चैव संस्थिताः
नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वताग्रेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्याः महाविशाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। इति श्रीसर्पस्तोत्रम् सम्पूर्णम्।